श्रीविष्णुस्तोत्रम् अदितिरुवाच। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन, सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय रूपाय महात्मने, सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे, सद्भक्तजनवात्सल्य शालिने मंगलात्मने। यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा, तस्मादिपुरुषं देवं नमामि हार्तसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः, तं नमामि जगद्जेतुं समायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं, जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका, अवापुः परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः, अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगम्। यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः, करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं, नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु, प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दन, इति लोकस्य नेता यस्तं नमामि जगद्गुरुं। ब्रह्माद्या अपि देवेश यन्मायापाशयन्त्रिता, न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते, प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी, उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत। मनश्च चन्द्रमा जातः सूर्यश्च चक्षुषु, मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत। ऋगजुःसामरूपाय सतस्वर्गतात्मने, षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन, सत्त्वादिगुणभेदेन लोकव्यापारकारण। नमस्ते बहुरूपाय रूपाय महात्मने, सर्वैकरूपरूपाय निर्गुणाय गुणात्मने। नमस्ते लोकनाथाय परम ज्ञानरूपिणे, सद्भक्तजनवात्सल्य शालिने मंगलात्मने। यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा, तस्मादिपुरुषं देवं नमामि हार्तसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः, तं नमामि जगद्जेतुं समायं चाप्यमायिनं। यस्यावलोकनं चित्रं मायोपद्रवकारणं, जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं। यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका, अवापुः परमां सिद्धिं तं वन्दे कमलाधवम्। यस्य ब्रह्मादयो देवा महिमानं न वै विदुः, अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगम्। यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः, करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं। यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं, नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम्। अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु, प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम्। हरिरूपी महादेव शिवरूपी जनार्दन, इति लोकस्य नेता यस्तं नमामि जगद्गुरुं। ब्रह्माद्या अपि देवेश यन्मायापाशयन्त्रिता, न जानन्ति परं भावं तं वन्दे सर्वनायकम्। हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते, प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणम्। यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी, उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत।
मनश्च चन्द्रमा जातो जातः सूर्यश्च चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत दिग्जुहुषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातो जातः सूर्यश्च चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत दिग्जुहुषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते
प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत ऋगजुःषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते प्रमाणातीतसद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत ऋगजुःषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्थसिद्धये। श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं
ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत ऋगजुःषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्तसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्जेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातः सूर्यश्च चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत ऋगजुःषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्तसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्जेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु
प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातः सूर्यस्य चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत दिग्जुहुषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्थसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्जेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म सुनिष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातः सूर्यस्य चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत दिग्जुहुषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्थसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्जेतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं
यज्ञेश्वरं यज्ञकर्म यज्ञकर्मसु निष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणम् हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातो जातः सूर्यस्य चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत ऋगजुःषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। नमस्ते देवदेवेश सर्वव्यापिन् जनार्दन सत्त्वादिगुणभेदेन लोकव्यापारकारण नमस्ते बहुरूपाय रूपाय महात्मने सर्वैकरूपरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परम ज्ञानरूपिणे सद्भक्तजनवात्सल्य शालिने मङ्गलात्मने यस्यावताररूपाणि हार्चयन्ति मुनीश्वरा तस्मादिपुरुषं देवं नमामि हार्थसिद्धये श्रुत्योऽयं न जानन्ति च सूरयः तं नमामि जगद्येतुं समायं चाप्यमायिनं यस्यावलोकनं चित्रं मायोपद्रवकारणं जगद्रूपं जगद्रेतुं तं वन्दे सर्ववन्दितं यत्पादाम्बुजकिलकिल सेवा रक्षितमस्तका अवापुः परमां सिद्धिं तं वन्दे कमलाद्धवं यस्य ब्रह्मादयो देवा महिमानं न वै विदुः अत्यासनं च भक्तानां तं वन्दे भक्तसन्निगं यो देवस्यक्तसङ्गानां शान्तानां करुणार्णवः करोतु आत्मनः सङ्गं तं देवं सङ्गवर्जितं यज्ञेश्वरं यज्ञकर्म यज्ञकर्मसु निष्ठितं नमामि यज्ञफलदं यज्ञकर्म प्रबोधकम् अजामिलोऽपि पापात्मा यन्नामोच्चारणादनु प्राप्तवान् परमं धाम तं वन्दे लोकसाक्षिणं हरिरूपी महादेव शिवरूपी जनार्दन इति लोकस्य नेता यस्तं नमामि जगद्गुरुं ब्रह्माद्या अपि देवेश यन्माया पाशयन्त्रिता न जानन्ति परं भावं तं वन्दे सर्वनायकं हत्पद्मस्थोऽपि योग्यानां दूरस्थ इव भाषते प्रमाणातीत सद्भावस्तं वन्दे ज्ञानसाक्षिणं यन्मुखा ब्राह्मणो जातो बाहुभ्यां क्षत्रियो जनी उर्वो वैश्यः समुत्पन्न पदभ्यां शूद्रोऽभ्यजायत मनश्च चन्द्रमा जातो जातः सूर्यस्य चक्षुषु मुखाद् गिरस्तथेन्द्रस्य प्राणादायुरजायत ऋगजुःषामरूपाय सतस्वर्गतात्मने षडङ्गरूपिणे तुभ्यं भूयो भूयो नमो नमः। इति श्रीविष्णुस्तोत्रम् श्रीनारायणार्पणमस्तु। ॐ श्रीनारायणाय नमः।